ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः। परवरद सर्वजनं मे वशमानय स्वाहा। ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः। शिवशक्त्यैकरूपिण्यै नमः। ॐ नमः शिवाय। ॐ श्री गुरुभ्यो नमः। मगलचल्ल वेणुगोपाल दत्तात्रेय नमः। ओम श्री विष्णवे नमः। श्री वराह कवचम्। आद्यं रङ्गमिति प्रोक्तं विमानं रङ्गसंहितं श्रीमुष्टं वेङ्कटाद्रिं च सालग्रामं च नैमिषं स्तोताद्रिं पुष्करं चैव नरनारायणाश्रमम् अष्टौ मे मूर्तयः सन्ति स्वयं व्यक्ता महीतले। श्रीसूत उवाच श्रीरुद्रमुखनिर्णीतमुरारिगुणसत्कथा सन्तुष्टा पार्वती प्राह शङ्करं लोकशङ्करं। श्रीपार्वती उवाच श्रीमुष्णेशस्य महात्म्यं वराहस्य महात्मनः श्रुत्वा तृप्तिर्न मे जाता मनः कौतूहलायते श्रोतुं तद्देव माहात्म्यं तस्माद्वर्णय मे पुनः। श्रीशङ्कर उवाच शृणु देवी प्रवक्ष्यामि श्रीमुष्णेशस्य वैभवं यस्य श्रवणमात्रेण महापापैः प्रमुच्यते। सर्वेषामेव तीर्थानां तीर्थराजोऽभिधीयते नित्यपुष्करिणी नाम्नी श्रीमुष्णेया च वर्तते। ज्ञाताश्रमापहा पुण्या वराहश्रमवारिणा विष्णोरङ्गुष्ठसंस्पर्शात् पुण्यदा खलु जाह्नवी। विष्णो सर्वाङ्गसम्भूता नित्यपुष्करिणी शुभा महानदी सहस्रेण नित्यदा सङ्गता शुभा। सकृत्स्नात्वा विमुक्तागः सद्यो याति हरे पदं तस्या आग्नेयभागे तु अश्वत्थच्छाययोदके स्नानं कृत्वा पिप्पलस्य कृत्वा चापि प्रदक्षिणं दृष्ट्वा श्वेतवराहं च मासमेकं नयेद्यदि कालमृत्युं विनिर्जित्य श्रिया परमया युतः आदिव्याधिविनिर्मुक्तो ग्रहपीडा विवर्जितः भुक्त्वा भोगाननेकांश्च मोक्षमन्ते व्रजे ध्रुवम्। अश्वत्थमूले अर्कवारे नित्यपुष्करिणी तटे वराहकवचं जप्त्वा शतवारं जितेन्द्रियः क्षयापस्मारकुष्ठाद्यैः महारोगैः प्रमुच्यते। वराहकवचं यस्तु प्रत्यहं पठते यदि शत्रुपीडा विनिर्मुक्तो भूपतित्वमवाप्नुयात् लिखित्वा धारयेद्यस्तु बाहुमूले जलेधवा। भूतप्रेतपिशाचाद्याः यक्षगन्धर्वराक्षसाः शत्रवो घोरकर्माणो ये चान्ये विषजन्तवः नष्टदर्पा विनश्यन्ति विद्रवन्ति
दिशो दश। श्रीपार्वती उवाच तद्ब्रूहि कवचं मह्यं येन गुप्तो जगत्त्रये देववन्मत्तः मत्यः सर्वशत्रुविभीषणः येनाप्नोति च साम्राज्यं तन्मे ब्रूहि सदाशिव। श्रीशङ्कर उवाच शृणु कल्याणि वक्ष्यामि वाराहकवचं शुभं येन गुप्तो लभेन्मर्त्यो विजयं सर्वसम्पदम्। अंगरक्षाकरं पुण्यं महापातकनाशनं सर्वरोगप्रशमनं सर्वदुर्ग्रहनाशनम्। विषाविचारकृत्यादि शत्रुपीडानिवारणं नोक्तं स कस्यापि पूर्वं हि गोप्यात् गोप्यतरं यतः वराहेण पुरा प्रोक्तं मह्यं च परमेष्टिने युद्धेषु जयदं देवी शत्रुपीडानिवारणं वराहकवचात् गुप्तो न शुभं लभते नरः। वराहकवचस्यास्य ऋषिब्रह्मा प्रकीर्तितः छन्दोऽनुष्टुप्तधा देवो वराहो भूपरिग्रहः प्रक्षाल्य पादौ पाणी च सम्यगाचम्यवारिणा सुकृतस्वाङ्गकरन्यास सपवित्र उदङ्मुखः ॐ भूर्भुवः सुवरिते नमो भूपतयेऽपि च नमो भगवते पश्चात्वराहाय नमस्तदा। एवं षडङ्गं न्यासं च न्यसेदङ्गुलिशुक्रमात् नमः श्वेतवराहाय महाकोलाय भूपते यज्ञाङ्गाय शुभाङ्गाय सर्वज्ञाय परात्मने स्रवतुण्डाय धीराय परब्रह्मस्वरूपिणे वक्रदंष्ट्राय नित्याय नमोऽन्तैर्नामभिक्रमात् अङ्गुलीषु न्यसेद्विद्वान् करपृष्ठतलेष्वपि ज्ञात्वा श्वेतवराहं च पश्चान्मन्त्रमुदीरये ध्यानम्। ॐ श्वेतं वराहवपुषं क्षितिमुद्धरन्तं शङ्घारि सर्ववरपदाभययुक्तबाहुं ध्याये निजैश्च तनुभिः सकलैरुपेतं पूर्णं विभुं सकलवङ्कितसिद्धये अजं। कवचं वराहः पूर्वतः पातु दक्षिणे दण्डकन्तकः हिरण्याक्षहरः पातु पश्चिमे गदयायुतः उत्तरे भूमे हृत्पातु अधस्त्वाद्वायुवाहनः ऊर्ध्वं पातु ऋषिकेशो दिग्विदिक्षु गदाधरः प्रातः पातु प्रजानाथ कल्पकृत्सङ्गमेव तो मध्याह्ने वज्रकेशस्तु सायाह्ने सर्वपूजितः प्रदोषे पातु पद्माक्षो रात्रौ राजीवलोचनः निशीन्द्रः गर्वः पातु पातूषः परमेश्वर अटव्यामग्रजः पातु गमने गरुडासनः सले पातु महातेजा जले पात्यवनीपतिः गृहे पातु गृहाध्यक्षः पद्मनाभाः पुरोवतु झिल्लिका वरदः पातु स्वग्रामे करुणाकरः रणाग्रये दैत्यः पातु विषमे पातु चक्रभृत् रोगेषु वैद्यराजस्तु कोलो व्याधिषु रक्षतु तापत्रयात्रपो मूर्तिः कर्मपाशाश्च विश्वकृत् क्लेशकालेषु सर्वेषु पातु पद्मापतिर्विभुः हिरण्यगर्भसंस्तुत्यः पादौ पातु निरन्तरं
उल्बौ गुणाकरः पातु जङ्गे पातु जनार्दनः जानू च जयकृत् पातूरु पुरुषोत्तमः रक्ताक्षो जङ्घने जगने पातु रक्ताक्षो जघ्ने पातु कटिं विश्वम्भरोऽवतु पार्श्वे पातु सुराज्यर्थः पातु कुक्षिं परात्परः माविं ब्रह्मपिता पातु हृदयं हृदयेश्वरः महादंशस्तनौ पातु कण्ठं पातु विमुक्तिदः प्रभञ्जनपतिर्बाहो करौ कामपितावतो हस्तौ हंसपतिः पातु पातु सर्वाङ्गुलीहरिः सर्वाङ्गश्चिबुकं पातु पात्वोष्ठौ कालनेमिः मुखं तु मधुहा पातु दन्तान् दामोदरोऽवतु नासिकामव्ययः पातु नेत्रे सूर्येन्दुलोचनः पालं कर्मफलाद्यक्तः पातु कर्णौ महारथः शेषशायी शिरः पातु केशान् पातु निरामयः सर्वाङ्गं पातु सर्वेशः सदा पातु सतीश्चरः इतीदं कवचं पुण्यं वराहस्य महात्मनः अपटे शृणुयाद्वापे तस्य मृत्युर्विनश्यति तं नमस्यन्ति भूतानि भीता साञ्जलिपाणयः राजदास्युभयं नास्ति राज्यभ्रंशो न जायते यन्नामस्मरणात् पीता भीताः भूतवेतालराक्षसा महारोगाश्च नश्यन्ते सत्यं सत्यं वदाम्यहं कण्ठे तु कवचं बद्ध्वा वन्ध्या पुत्रवती भवेत् शत्रुसैन्यक्षयप्राप्तिः दुःखप्रशमनं तथा उत्पाददुर्निमित्तादिसूचितारिष्टन्नाशनम् ब्रह्मविद्या प्रबोधं च लभते नात्र संशयः धृत्वेदं कवचं पुण्यं मान्धाता परवीरः जित्वा तु शाम्बरीं मायां दैत्येन्द्रानवधीतणात् कवचेनावृतो भूत्वा देवेन्द्रोऽपि सुरारिः भूम्योपदिष्टकवचधारणान्नरकोऽपि च सर्वावद्यो जये भूत्वा महतीं कीर्तिमाप्तवान् अश्वत्थमूले अर्कवारे नित्यपुष्करिणी तटे वराहकवचं दत्यप्त्वा शतवारं पठेद्यदि अपूर्वराज्यसम्प्राप्तिं नष्टस्य पुनरागमं लभते नात्र सन्देहः सत्यमेतन्मयोदितं यत्वा वराहमन्त्रन्तो लक्ष्यमेकं निरन्तरं दशांशं तर्पणं होमं पायसेन घृतेन च कुर्वन् त्रिकालसन्ध्यासु कवचेनावृतो यदि भूमण्डलाधिपत्यं च लभते नात्र संशयः इदमुक्तं मया देवी गोपनीयं दुरात्मनां वराहकवचं पुण्यं संसारान्नवतारकं महापातकोटिघ्नं भुक्तिमुक्तिफलप्रदं वाच्यं पुत्राय शिष्याय सद्वृत्ताय सुधीमते श्रीसूतः इति पत्युर्वचः श्रुत्वा देवी सन्तुष्टमानसा विनायकगुहौ पुत्रौ प्रपेदे द्वौ सुरार्चितौ कवचस्य प्रभावेन लोकमाता च पार्वती एदं शृणुयो नित्यं यो वा पठति नित्यशः समुक्तः सर्वपापेभ्यो विष्णुलोके महीयते इति श्रीवराहकवचं सम्पूर्णं लोका समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु ओम शांति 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 स्वस्ति।